भूय महाबाहो सुन मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यसि वक्ष्यामि हितकामया न मे विदुःसुरगणाः प्रभवन्त महर्षयः अहमादतिरेवाटम् महर्षिराट सर्वतः व्योमानदमनादिच्च वेदिलोकमहेश्वरम् असबूढसमर्थेषु सर्वभावैत उच्यते बुद्धिर्ज्ञानमसम्मोहः समासक्तिर्दमशमः सुखं दुःखमहो भावः वयं च वयमेव च अहिंसा समता तुष्टिः तपोदानन्दसोयसः महति भावा भूतानां मत्त एव पृथक् महर्षय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः एषां लोक इमा प्रजाः एतां विभूतिर्योगं च मम यो वेति तत्त्वतः स्वविकम्प्येन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तपरस्परं कथयन्तस्तवादित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजता प्रीतिपूर्वकं तदा विबुद्धियोगं तं येन मामुपयान्ति ते तेषां मे मानुकम्पार्थम् अहमज्ञानजं तमः नाशन्याव्यापभावस्तः ज्ञानदीपेन भास्वता अर्जुनोवाच परब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् स्वयं चैतत्र भीषिपे अहुस्वावृषय सर्वे देवश्चेदारदस्तथा अस्तितो देवलो व्यासः स्वयं चैव प्रभीषिपे सर्ववेदतृतमध्ये यम्मां वदसि केशव न हि ते भगवद्व्यक्ति विदुर्देवनदानवाः. That's all, Bhagavad Gita.